इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः नरेन्द्रदत्त सेमवालः। आदौ मुख्यवार्ताः। प्रधानमन्त्रिणा नरेन्द्रमोदिना अद्य पेरिस नगरे AI एक्शन समिट इत्यस्मिन् कार्यक्रमे कृत्रिमबुद्धिमत्तायाः परिवर्तनकारिशक्तिः सबलं प्रतिपादिता। प्रधानमन्त्री नरेन्द्रमोदी प्रोक्तवान् यत् भारतं जीवाश्म ईंधन रहिता ऊर्जा क्षमता त्रिगुणितं संवर्ध्य पेरिस अनुबन्धस्य लक्ष्याणि साधयत् प्रथमं G20 राष्ट्रम् अस्ति। रक्षामन्त्री राजनाथ सिंहः प्रोक्तवान् यत् विकसितानि सुरक्षापरिदृश्यानि नवीनपद्धतीनां दृढतर सहभागित्वस्य च अपेक्षां कुर्वन्ति। डोनाल्ड ट्रम्पः इत्यनेन स्टील एल्यूमिनियम इत्यनयोः आयाते 25% शुल्कं संस्थापितम्। अपि च पंकज आडवाणी इत्यनेन स्वकीयं 36तमं पुरुष स्नूकर क्रीडायाः राष्ट्रिय पुरस्कारम् अधिगतम्। अथ वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदिना अद्य नैतिक शासनं समावेशी विकासः इत्यनयोः आवश्यकता रेखाङ्किता कुर्वता कृत्रिमबुद्धिमत्तायाः परिवर्तनकारी शक्तिः सबलं प्रतिपादिता। श्री मोदी पेरिस नगरे ग्रैंड पैलेस इत्यत्र आर्टिफिशियल इंटेलिजेंस एक्शन समिट इत्यस्मिन् कार्यक्रमे कथयन् आसीत्। सः फ्रांसस्य राष्ट्रपतिना एमेनुअल मैक्रोन इत्यनेन सह मिलित्वा शिखर सम्मेलनस्य सहाध्यक्षतां कुर्वन् अस्ति। शिखर सम्मेलनस्य आयोजकत्वेन सहाध्यक्षरूपेण च आमन्त्रितं कर्तुं सः राष्ट्रपति मैक्रोन इत्यस्मै आभारं व्यक्तीकुर्वन् अर्थव्यवस्था सुरक्षा समाजेषु AI इति कृत्रिमबुद्धिमत्तायाः दूरगामी प्रभावान् प्रकाशितवान्। सः सबलं प्रोक्तवान् यत् कृत्रिमबुद्धिमत्ता अभूतपूर्वगत्या विकसिता भवति। अतः कृत्रिमबुद्धिमत्तायाः दायित्वपूर्णं शासनं सुनिश्चितं कर्तुं सामूहिकस्य वैश्विकप्रयासस्य आवश्यकता वर्तते। सः प्रोक्तवान् यत् भारतेन निम्नतम मूल्यमाश्रित्य 1.4 अधिकेभ्यः जनेभ्यः सार्वजनिक आधारभूत तन्त्रस्य सफल निर्माणं कृतमस्ति। श्री मोदी प्रोक्तवान् यत् कृत्रिम बुद्धिमत्तायाः शासनं न केवलं प्रतिद्वन्द्वितां प्रबन्धितं कर्तुं भवति, अपितु अनेन नवाचाराय वैश्विक कल्याणाय अपि अवसराः प्राप्यन्ते। सः प्रोक्तवान् यत् विश्वेन कृत्रिम बुद्धिमत्ता नवाचारयोः विषये चर्चा करणीया। सः प्रोक्तवान् यत् कृत्रिम बुद्धिमत्ता सर्वेभ्यः विशिष्टरूपेण वैश्विक दक्षिणं प्रति प्रयाणं सुनिश्चितं कर्तुमस्ति। सः प्रोक्तवान् यत् कृत्रिम बुद्धिमत्तायाः साहाय्येन स्वास्थ्य, शिक्षा, कृषि चेत्यादिभिः सह अन्येषु क्षेत्रेषु लक्षाधिकानां जनानां जीवन परिवर्तनं भवितुं शक्नोति। प्रधानमन्त्रिणा नरेन्द्रमोदिना साइबर सुरक्षा, भ्रामक सूचना, प्रवञ्चना चेत्यादिभिः सम्बद्धाः चिन्ताः दूरीकर्तुं सर्वे आहूताः सन्ति। सः प्रोक्तवान् यत् अस्माभिः सुनिश्चितं कर्तव्यं यत् प्रौद्योगिक्याः प्रभावोपयोगितायै स्थानीयं पारिस्थितिकतन्त्रं सुदृढं स्यात्। प्रधानमन्त्री नरेन्द्रमोदी प्रोक्तवान् यत् भारतं नागरिकाणां कृते कृत्रिम बुद्धिमत्तायाः अनुप्रयोगान् विकसति। श्री मोदी प्रतिपादितवान् यत् भारतं सूचना गोपनीयतायै कृत्रिम बुद्धिमत्तायाः प्रयोगे वैधानिक समाधानेषु च अग्रमम् अस्ति। प्रधानमन्त्रिणा नरेन्द्रमोदिना प्रोक्तं यत् भारतं गत दशके दशमस्थानम् अतिक्रम्य पञ्चमी बृहत्तमार्थव्यवस्था अभवत्। अद्य दृश्यसंवादमाध्यमेन भारत ऊर्जा सप्ताह इत्यस्य उद्घाटनावसरे प्रधानमन्त्रिणा नरेन्द्रमोदिना एतत् प्रोक्तम्। भारतस्य सौरविद्युत् उत्पादनक्षमता गतदर्शवर्षेषु 32 गुणिता संवर्धिता, यया देशः विश्वस्य तृतीयः बृहत्तमः सौरविद्युत् उत्पादकः अभवत् इति प्रधानमन्त्री अवदत्। सः प्रोक्तवान् यत् भारतस्य जीवाश्म ईंधन रहिता ऊर्जा क्षमता त्रिगुणिता वर्धिता अस्ति। तथा च पेरिस अनुबन्धस्य लक्ष्याणि साधयत् भारतं प्रथमं G20 राष्ट्रम् अस्ति। आज भारत की बायोफ्यूल्स इंडस्ट्री तेजी से ग्रो करने के लिए तैयार है। हमारे पास 500 मिलियन मैट्रिक टन्स का सस्टेनेबल फीड स्टॉक है। इंडिया की G20 प्रेसिडेंसी के दौरान ग्लोबल बायोफ्यूल्स अलायंस बना और लगातार एक्सपांड हो रहा है। इससे 28 नेशंस और 12 इंटरनेशनल ऑर्गेनाइजेशंस जुड़ चुके हैं। भारतं न केवलं स्वप्रगतौ अपितु विश्वस्य प्रगतौ अपि योगदानं प्रयच्छति इति अपि प्रधानमन्त्रिणा मोदिना अवधानं दत्तम्। सः अवदत् यत् एतत् कार्यं साधयितुं देशस्य ऊर्जाक्षेत्रं महत्वपूर्णां भूमिकां निर्वहति।
श्रीमोदीवर्यः अवदत् यत् अद्य भारतस्य जैव ईंधन उद्योगः द्रुतगत्या वर्धमानः अस्ति। इथेनॉल मिश्रणस्य उल्लेखं कुर्वन् श्रीमोदीवर्यः प्रोक्तवान् यत् देशे सम्प्रति 90% इथेनॉल इत्यस्य मिश्रणं भवति, येन वैदेशिक मुद्रायाः रक्षणे साहाय्यं कृतम्। आज भारत 19% इथेनॉल ब्लेंडिंग कर रहा है। इससे फॉरेन एक्सचेंज की सेविंग हुई है और सब्सटेंशियल फार्मर रेवेन्यू जनरेट हुआ। साथ ही CO2 एमिशंस में सिग्निफिकेंट कट भी आया है। हम अक्टूबर 2025 से पहले ही 20% इथेनॉल मैंडेट अचीव करने की राह पर है। अस्य वर्षस्य अक्टोबर मासात् पूर्वं भारतं 20% इथेनॉल सम्मिश्रणस्य लक्ष्यं साधयिष्यति इति प्रधानमन्त्रिणा प्रोक्तम्। सः पुनः प्रोक्तवान् यत् आगामि दशकद्वयं विकसित भारतस्य कृते महत्वपूर्णं भविष्यति। संस्कृत वार्तायाः संस्करणम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज ऑन एआईआर इति चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। सम्प्रति कुम्भ महावार्ताः। श्वः माघ पूर्णिमायाः पुण्यावसरे अमृतस्नानात् पूर्वं प्रयागराज महाकुम्भे सर्वविध सज्जताः द्रुतगत्या प्रचलन्ति। अस्मिन् अवसरे कल्पवासिनः संगमक्षेत्रस्य समीपे अस्थायिवासेषु निवसन्ति। अस्मिन् वर्षे महाकुम्भे 10 लक्षाधिकाः श्रद्धालवः कल्पवासं कृतवन्तः। उत्तरप्रदेश सर्वकारेण भक्तानां कृते आवश्यक सेवाः प्रदातुं प्रभावी यातायात प्रबन्धनस्य च विशेष व्यवस्थाः क्रियन्ते। उत्तर रेल विभागेन सूचितं यत् प्रयागराजे महाकुम्भस्यावसरे भक्तानां सौविध्यं मनसि निध्याय अद्य 93 रेलयानानि प्रचालितानि भविष्यन्ति। ह्यः 34,300 यावत् रेलयानानि प्रचालितानि आसन्। उत्तर रेलवे विभागस्य मुख्य जनसम्पर्क पदाधिकारी हिमांशु शेखरः उक्तवान् यत् प्रयागराजस्य सर्वेषु 8 स्थानकेषु यात्रिणां कृते सर्वविध सुविधाः उपलभ्यन्ते। सः जनैः आग्रहं कृतवान् यत् तैः रेलयानानां निरस्तीकरणसम्बद्धेषु मिथ्याप्रचारेषु ध्यानं न दातव्यम्। संस्कृतवार्ता कक्षतः पुनीत त्रिपाठी। अमेरिकायाः राष्ट्रपतिः डोनाल्ड ट्रम्प इत्यनेन स्टील एल्यूमिनियम इत्यनयोः आयाते 25% शुल्कं स्थापितुम् आदेशः हस्ताक्षरितः। एतत् शुल्कं स्टील एल्यूमिनियम इत्यनयोः सर्वेषु अमेरिकीयायातेषु व्यापकरूपेण प्रतिस्थास्यते। अनेन कनाडा मैक्सिको देशौ प्रभावितो भविष्यतः। अमेरिकायाः शीर्षतमो वैदेशिकापूर्तिकर्तारौ च स्तः। रक्षामन्त्री राजनाथ सिंह अवदत् यत् दौर्बल्येन अन्ताराष्ट्रिय व्यवस्था शान्ति च सुनिश्चिता न कर्तुं शक्यते। श्री सिंहवर्य अद्य बेंगलुरु नगरे एरो इंडिया शो इत्यस्य अवसरे रक्षामन्त्रिणां सम्मेलनं सम्बोधयन् आसीत्। सः प्रोक्तवान् यत् विकसितानि सुरक्षा परिदृश्यानि नवीनपद्धतीनां दृढतर सहभागित्वस्य च अपेक्षां कुर्वन्ति। प्रसारभारती इत्यस्य मुख्य कार्यकारी अधिकारी गौरव द्विवेदी अद्य मुम्बई नगरे आकाशवाण्याः दूरदर्शनस्य च अधिकारिभिः सह मेलनं कृतवान्। सभायां श्रीद्विवेदी सर्वान् विभागान् समीक्षितवान् तथा च आकाशवाणी दूरदर्शनयोः कार्यक्रमाः प्रेक्षकाणाम् अभिरुचिम् आधृत्य भवेयुः इति सूचितवान्। श्रीद्विवेदी अस्मिन् वर्षे मे मासस्य 1 तः 4 दिनाङ्कं यावत् मुम्बय्याम् आयोजनाय निर्धारितस्य वेब्स शिखर सम्मेलनस्य सज्जतां समीक्षितवान्। पंकज आडवाणी इत्यनेन भारतीय क्यू स्पोर्ट्स इत्यस्मिन् स्वकीयं प्रदर्शनं दर्शयाता मध्यप्रदेशस्य यशवंत क्लब इत्यत्र अन्तिमद्वन्द्वे ब्रिजेश दमानी इत्येषः एकाङ्कं विरुध्य 5 क्रीडनाङ्कैः पराजित्य विजयेन सह स्वकीयं 36तमं राष्ट्रिय पुरस्कारं 10 च पुरुष स्नूकर इत्यस्य पुरस्कारम् अधिगतम्। अस्य मासस्य 15 दिनाङ्कात् भविष्यमाणे एशियाई स्नूकर चैम्पियनशिप इत्यस्मिन् क्रीडाद्वन्द्वे आडवाणी दमानी द्वावेव अधुना अन्ताराष्ट्रिय गौरवं प्राप्तुं प्रयतिष्यते इति वार्ताः।